कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। सप्ताशीतितमोस्तवः। परीक्षेदुवाच ब्रह्मन् ब्रह्मण्यनिर्देश्ये निर्गुणे गुणवृत्तयः कथं क्षरन्ति श्रुतयः साक्षात् सदसदः परे। श्रीशुक उवाच बुद्धीन्द्रियमनः प्राणान् जनानामसृजत् प्रभुः मात्रार्थं च भवार्थं च आत्मनेयकल्पनाय च। सैषायुपनिषद् ब्राह्मी पूर्वेषां पूर्वजैर्धृता श्रद्धया धारयेद्यस्तां क्षेमं गच्छेदकिञ्चनः। अत्र ते वर्णयिष्यामि गाथां नारायणान्वितां नारदस्य च संवादं ऋषिर्नारायणस्य च। एकदा नारदो लोकान् पर्यटन् भगवत्प्रियः सनातनमर्षिं द्रष्टुं ययौ नारायणाश्रमं। यो वै भारतवर्षेऽस्मिन् क्षेमाय स्वस्तये नृणां धर्मज्ञानसमुपेतम् आकल्पादास्थितस्तपः। तत्रोपविष्टं ऋषिभिः कलापग्रामवासिभिः परितं प्रणतो पृच्छत् इदमेव कुरुद्वः। तस्मै ह्यवोचत् भगवान् ऋषीणां शृण्वतामिदं। यो ब्रह्मवादः पूर्वेषां जनलोकनिवासिनां। श्रीभगवानुवाच स्वायम्भुव ब्रह्मसत्रं जनलोके भवत्पुरा। तत्र स्थानां मानसानां मुनीनामुर्ध्वरेतसां। श्वेतद्वीपं गतवती त्वयि द्रष्टुं तदीश्वरं। ब्रह्मवादसु संवृत्तः श्रुतयो यत्र शेरते तत्र आयमभूत्प्रश्नस्त्वं मां यमनुपृच्छसि। तुल्यश्रुततपःशीलास्तुल्यस्वीयारिमध्यमा अपि चक्रुः प्रवचनम् एकं शुश्रूषवोपरे। सनन्दन उवाच स्वसृष्टमिदमापीय शयानं सह शक्तिभिः तदन्ते बोधयाञ्चक्रुस्तल्लिङ्गैः श्रुतयः परं। यथा शयानं सम्राजं वन्दिनस्तत्पराक्रमैः प्रत्युषेभ्येत शुश्लोकैर्बोधयन्त्यनुजीविनः।